भूरिभेद तत्र उद्भवस्थितिलयात्मकं वपुः कृत्यत्रयात्मकं वपुः अर्थात उत्पत्तिस्थितिलयहेतुभूतां भगवत्याः यद् शरीरं तं भगवत्याः भक्ताः स्मरन्ति। भूरिभेदमपरं तस्य अवान्तरभेदाः सन्ति। अवान्तरभेदाः कति सन्ति? सृष्टिस्थितिलय स्थितिसमाहार स्थितितुर्य इति स्थितिसंहार स्थितितुर्य लय सृष्टि लय स्थिति लय संहार लय तुर्य। तो एवं अस्य अवान्तर भेदाः अपि भवन्ति। तत्सर्वं भगवत्या एव रूपाणि इति तान् सर्वान् ते स्मरन्ति। तव भेदान् ते अपरं वपुः आगमेषु स्मरन्ति। भूरिभेदं ते अन्यत् अवस्थारूपम् और अन्यत्रापि यत्किमपि भवत्याः अवान्तरभेदाः सन्ति तान् स्मरन्ति ध्यायन्ति उपासते इति वा अर्थः। तो वैखरी प्रभृति वाक्त्रयं परे वैखरी इति वाक्त्रयं परा पुरा प्रोक्तं परा परमेश्वरेण अविनाभावभूता पृथक् न गण्यते। अतएव मध्य पश्यन्ति मध्यमा वैखरीणाम् एव अत्र ग्रहणं वाक्त्रयम्। भगवत्या एव स्वरूपं पुरा प्राक्तने 32तमे श्लोके मीमांसितम्। मेयमानमिति कर्तृलक्षणं मेयात्मकं मानात्मकं और मात्र मान मे और माता प्रमातृत्वं तत्र मातृलक्षणम् इत्यपि कश्चित् पाठभेदः भवितव्यः। तो प्रमाता प्रमाण प्रमेय इति भेदात्मकम्। कर्तृ ज्ञान और इच्छा ज्ञान इच्छा क्रिया इत्यात्मकम्। उद्भव स्थिति लयात्मकम्। तो एवं एकायाः एव भगवत्याः बहुविधाः भेदाः सन्ति स्मर्यन्ते उपासकैः आराध्यन्ते। अथाधुना शक्तितत्त्वस्य परम् अपरं चेति द्वैविध्यं परिकल्प्य च तत्त्वं परमशिव सामरस्यापन्नम् अविकारी अव्यवहार्यं वाङ्मनसा गोचरम् अतद्व्यावृत्या उपनिषत् प्रतिपाद्यम् इदं तत् इति व्यपदेश शून्यं भवति। परम तत्त्वम् औपनिषद् ब्रह्म यद्भवति तस्य ब्रह्मणः शक्तिः तत्र शक्तिशक्तं यत् शक्तिमतोरभेदा अभेदविपेक्षया ब्रह्म एव शक्तिः शक्तिरेव ब्रह्म। अतएव सा शक्तिः ब्रह्मात्मिका शक्तिः भगवत्याः परमं रूपं। तो तत्र परमशिव सामरस्यापन्नं परमशिवेन समरसीभूताः अविनाभावभूताः अव्यवहार्यं अलक्षणमचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययसारं तत्र अलक्षणम् अचिन्त्यम् अव्यपदेशम् अव्यवहार्यं व्यवहारादि व्यवहारात् परे। तो वेदांति मते व्यवहारः भवति अंतःकरणे शब्दस्फुरणम्। अंतःकरणे शब्दस्य अगजटादि शब्दानां स्मरणसमकालिकम् एव व्यवहारः आरभति। स च व्यवहारः तत्र जगज्जन्मादि हेतुत्वं प्रपञ्चस्य तत्र प्रसरानुप्रसर इति रीत्या प्रपञ्चस्य आसमन्तात् तत्र किं भवति प्रसरः प्रपञ्चस्य तद्व्यवहारं क्वचिदस्याः परमं जगाम। तो एवं भवति व्यवहारः। तो तद् परायाः परमेश्वरेण ऐकलौल्यताम् आपन्नायाः तन्न भवति प्रसरव्याघातः। तत्र तस्य नावृतरूपत्वात् न निरोधोऽस्ति कुत्रचित्। तत्र निरोधः सति प्रसरे निरोधः स्यात्। निरोधः नाम प्रसरव्याघातः। तत् परावस्थायां संवितशक्तेः स्पन्दात्मिकाया भगवत्याः प्रसरव्याघातः न भवति। यतो हि तत्र तद्व्यतिरिक्तं किञ्चित् न वर्तते। सर्वं परमेश्वर अविनाभावभूतायाः यत्र यत्र न सावस्थानया शिव तत्र सर्वव्यापकत्वात् परमेश्वरस्य शरीरत्वात् क्वापि प्रसरव्याघातः अर्थात् तत्र प्रसर एव नास्ति। यतो हि व्याघातः स्यात्।
तो अतएव अव्यवहार्यम्। वांग मनसा गोचरम् अतद्व्यावृत्य, तद्वाङ्मनसयोः तत्र विषयः नास्ति। केनेषितं केनेषितं पतति प्रेषितं मनः, केन वाक् प्रथमः प्रैति युक्तः इत्यादि तत्र ताण्ड्य तल्वकार उपनिषदि भगवत्याः स्वरूपम् एवं निर्णीतं। न केवलं वचसा परद वचो वचसाम् अविषयः, किन्तु वचोभिः वाग् एव यस्य सकाशात् प्रसरति। अधिष्ठानभूता खलु पराम्बा कस्य मध्यमा पश्यन्ति मध्यमा वैखर्यादि दशासु आपन्नायाः वाचां प्रसरस्य। वाङ्मनसा गोचरम् अतद्व्यावृत्या, अतद् तो तस्य निरूपणं कथं स्यात्? मनसापि अगम्यः, वचसाप्यगम्यः, व्यवहारा नरः, तस्य तस्य प्रतिपादनं कथं स्यात्? तस्य प्रतिपाद्यम् इदं तद् इति व्यपदेशशून्यम्। इदं तत् इति व्यपदेशशून्यम्। इदं तत् इति इदमित्थम् इति रूपेण निर्देशा नरः। तत्र कीदृशी भगवती तादृशी वा इति तत्र स्वसंविदाकारा स्वप्रकाशात्मकत्वात् सजातीय विजातीय भेदशून्यत्वात् कश्चित् अन्यत्र तस्य सिद्ध्यर्थं कश्चित् सद्वितीयत्वापेक्षा न भवति, द्वितीयः न अपेक्षते। अतएव इदम् इति विपदेशशून्यम् उपनिषत् प्रतिपाद्यम्। उपनिषदाम् एव किम् अन्त्यप्रमाणत्वात् भगवत्याः विषये, भगवत्या ब्रह्मात्मकत्व विषये अपि उपनिषदाम् एव प्रामाण्यं वर्तते। शोभनं जी, भट्ट जी। जी स्वामी। उपनिषद प्रामाण्यं तत्र उक्तं। ये काक्वा उच्यते एकस्मिन् स्तवने, कथं ते विन्दन्ते पदकिसलये पार्वती पदं श्रुतीनाम् ऊर्धानं, तत्र कठिनाः श्रुतीनां मूर्धानं, श्रुतिमूर्धा उपनिषद्भागः अतीव कठिनं। तत्र तस्य तात्पर्यादिविधौ श्रुति उपनिषदां तात्पर्यम् अतीव दुरूह, येन केनापि तत्र काठिन्यं भवति दुरूहे। मृदुकिसलये पार्वती पदं, तव पदम् अतीव कोमलं, तो ते कथं प्राप्तुं शक्नुवन्ति? एवम् उपनिषदामपि उपनिषदप्रतिपाद्यम् उपनिषदापि महता कष्टेन अतद्व्यावृत्तिपूर्वकं नैदं नेदम् इत्यादि विधानेन परमेश्वरेण भगवतेन अविनाभावापन्नायाः भगवत्याः महता कष्टेन यथा कथञ्चित् निरूपणं क्रियते। श्रवणं जी? जी स्वामी चरण। एवं मणि जी। प्रणमन्ति स्वामी चरण। स्वामी चरण इदानीम् अहं मार्गे अस्मि स्वामी चरण। प्रतीयते तत्र अवधानं भविष्यति। अव्यवहार्यम्। अच्छा, अपरं तु एतावता परमं रूपं प्रतिपादितम्। परास्य शक्तिर्विविधैव श्रूयते। सा पराशक्तिः द्विप्रकारा, परा अपरा च। तो अर्थात अपरापि शक्तिः परमेश्वरस्य एव स्वरूपभूता। अपरं तु शब्दार्थो भयात्मके जगति वैखरी मध्यमा पश्यन्ति रूपं शब्दात्मक। मेयमानमिति मात्र रूप अर्थलक्षणम्। द्विप्रकारा सृष्टिर्भवति आगमिकानां मध्ये। शाब्दी सृष्टिः, आर्थी सृष्टिः। शाब्दी सृष्टिः भवति विमर्शात्मिका। तत्र भगवती विमर्शरूपिणी परादि रूपेण, वामा ज्येष्ठा रौद्र्यम्बिका रूपेण, परा मध्यमा पश्यन्ति इत्यादि रूपेण, वाक्चतुष्टय रूपेण, वाक्त्रय रूपेण वा वाग्त्रयरूपेण वा आविर्भवति। परे तत्र तत्रैव मात्र मेयमानमिति मात्र रूपम् अर्थलक्षणम्। अर्थात वैखरी मध्यमा पश्यन्ति इत्यादि शब्दात्मिका शाब्दी सृष्टिः, आर्थी सृष्टिः मेयमानमिति इति लक्षणम्। विशुद्धागम सिद्धान्ते तु शाब्दी सृष्टिर्भवति वर्णात्मिका, मंत्रात्मिका और अक्षरात्मिका। वर्णात्मिका, कलात्मिका, मंत्रात्मिका और वर्णात्मिका त्रिप्रकारा सृष्टिर्भवति। विमर्शाध्वे प्रकाशाध्वे भवति तत्त्वात्मिका, कलात्मिका, भुवनात्मिका। तो उभयोः
अपि अविनाभावम् इच्छन्ति आगमिकाः। अत एव तत्र वैखरीमध्यमा पश्यन्ति इति शाब्दिदृष्टिः विमर्शात्मिका, मेयमानमिति मातृरूपम् अर्थलक्षणा आर्थी सृष्टिः तद्भवति तत्त्वकला भुवनात्मिका। तो एवं दृक्प्रकाराः या यद्रूपं भगवत्याः आसाद्यते तस्मिन् किञ्चित् स्थूलतामापन्नाः, किञ्चित् आश्यानतामापन्ना भगवती भवति अपरा शक्तिः, अपरा। उद्भवस्थितिलयात्मकं तु अर्थानामवस्थारूपम् इत्येव भूरिभेदं शक्तिकार्यत्वात् तु तत्र उद्भवस्थितिलयः सृष्टिस्थितिलय इत्यादि वाचाम् अपि भवति। यद्यपि वाचामपि उत्पत्तिस्थितिलयः वाङ्मयस्य वर्णात्मकत्वात् एतेषामपि भवति, किन्तु प्रामुख्येन तत्र ये परिणामहेतुः पदार्थानां परिणामहेतुः तद् ये भर्तृहरिणा कालः कथं परिभाषितम्? भूतानां वा शर्मावाग भूतानां परिणामहेतुभूता भूतः परिणामहेतुः कालः। तो तत्र परिणामः अवस्थासु परिणामः प्रायशः अर्थस्यैव इच्छन्ति विचारकैः। अवस्था इत्यादि अवस्था रूप परिणामः अर्धनामेव तावत् स्वीकृतम्। तो येषां शक्तिकार्यत्वात् शक्तेः स्वरूपम् इति आगमेषु स्मर्यमाणं मातुर्माहात्म्योपब्रह्मगतया स्तुत्यै निबध्नाति। तत्र तत्सर्वं तस्य परिणामस्य सृष्टि आर्थी सृष्टेः उद्भवस्थितिलयादि परिणामहेतुभूता और मान मात्र मेय विभागस्य हेतुभूता वैखरी प्रभृतिषु वाचां प्रसरस्य भी हेतुभूता। अर्थात अपराशक्तिः पराशक्तिः या अपराभावं प्राप्य भागादिकं मात्रमानमेय लक्षणम् उद्भवस्थितिलयात्मिका भवति। तत्सर्वं भगवती एव आपाततः इति मातुः महात्म्यम् उपबृंहकतया स्तौति स्तुत्यै निबध्नाति। वैखरी प्रवृत्ति वाक्त्रयं परे इत्यादि। हे परे, अच्छा ये परे अस्य अनन्तरी अर्थे परे नास्ति, परे सम्बुद्ध्यन्तं वर्तते। यतो हि परा इति यदि सम्मिल्यते यत्र सम्मिल्यते तर्हि वाक्चतुष्टयं स्यात्। वैखरी प्रवृत्ति वाक्त्रयं परे, हे पराम्बिका, हे पराम्बिके वैखरी प्रवृत्ति वाक्त्रयं मेयमान इति कर्तृलक्षणम् उद्भवस्थितिलयात्मकं यत्तव शरीरं स्थूलं शरीरं तत् भूरिभेदमपरं ते स्मरन्ति आगमिकाः तव एव त्वमेव ईदृशीं भेदापन्ना नान्या इति आगमिकाः भवत्याः उपहितम् अपि रूपम् अभ्यर्थयन्ति विशुद्धं च रूपं च विशुद्धम् अपि रूपं भगवत्याः समाराधते। एतच्चतुष्टयरूपम् अर्थजातम् उद्भवस्थितिलयात्मकम् अर्थाख्यम् अवस्थारूपम् एव भूरिवेदं ते अपरं वपुरागमेषु स्मरन्ति आगमाचार्याः इति योजना। अत्र ईश्वरं वपुर्द्विविधं शक्तेः उदयेन सविशेषं विश्वमूर्ति इति एकम्, शक्तेः प्रशान्त्या च निर्विशेषम् अदृष्टरूपम् इति द्वितीयम्। तत्र आद्ये शक्तेरुदयेन पञ्चप्राणसृष्टिरेव सर्वतः प्राग् इति तन्त्रागममार्गमाश्रित्य मातुर्महात्म्यं वर्णयति। तो मातुः प्राणानाम् आदिमत्वं सर्वं जनयति प्राणः चेतोंशून् पुरुष पृथक् इत्यस्मदाचार्य गौडपादाचार्यैः अपि एवं स्वीकृतं। सर्वं जनयते प्राणः चेतोंशून् पुरुषः पृथक्। पुरुषः प्राणान् सर्वादौ प्राणेभ्यः प्राणस्य एव तत्र प्राथम्यं वर्तते। द्विप्रकारं भगवत्याः उपरि उक्तं द्विप्रकारं रूपं तत्र सविशेषं मूर्तरूपं विश्वरूपं शक्त्यात्मकं शक्तेः प्रशान्त्या च प्रशान्त्या
च निर्विशेषम् अदृष्टरूपम् इति द्वितीयम्। एक विश्वमूर्तम् अभिव्यक्तम् यत् सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं। तत्र सर्वरूपरूपत्वात् सर्वव्यापकत्वात् यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वतश्च यः यश्च सर्वमयः नित्यं तस्मै सर्वात्मने नमः। एवं सर्वात्मकत्वं शास्त्रेषु एवं परिभाषितम्। यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वतश्च यः एवं भवति भगवत्याः सविशेषं रूपम्। त्रिव्याप्ति व्यापक भेदाग्रह पूर्वकं भवति सविशेषं विश्वमूर्तम्। और शक्तेः प्रशान्ताया शक्तिः प्रशम्यको परशिवे प्रविलीयते। परशिवे ऐक्यमापन्नायाः शक्तेः निर्विशेषम् अदृष्टस्वरूपम् इति द्वितीयम्। तो एवं द्विप्रकारा शक्तिः सविशेषं विश्वाकारा और निर्विशेषं परमेश्वराकारा। शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितो सम्बन्धः वां समरसपरानन्दपरयो। तो यावत् शेषशेषि सम्बन्धः तावत् भगवत्याः अपरं रूपम्। यावत् केवलं निर्विशेषतया निस्तरङ्गचिदाम्बुधौ तत्र किं क्षोभादिरहितः निस्तरङ्गतया भगवत्या परमेश्वरे अवस्थितिर्भवति तदानीं भवति निर्विशेष रूपं तद् अदृष्टस्वरूपम्। अर्थात् तत् योगादिभिरपि स्वात्मा भेदेन एव उपगन्तुं शक्यते। तस्य इदङ्कारास्पदत्वम् अर्थात् प्रमातृ मेयकोटौ कदानीमपि तस्य समावेशः तस्य अन्तर्भावः न भवति। अतएव अदृष्टस्वरूपम्। तत्र आद्ये शक्तेः उदयेन पञ्चप्राणसृष्टिरेव सर्वतः प्राक् सर्वादौ पञ्चप्राणसृष्टिः। विश्वमूर्ति अदृष्टविग्रहम् विश्वमूर्ति यदृष्टविग्रहम् यददृष्टविग्रहम् यद अदृष्टविग्रहम् तत्प्रशान्तिपदमैश्वरं वपुः प्रशान्तिपदमैश्वरं वपुः तत्र ते य उदयः कुलेशितम् तत्र ते य उदयः कुलेशितम् सृष्टिराश्रयति पञ्चवाहता। दृष्टिराश्रयति पञ्चवाहता। अस्य पदसङ्गतिः एवमपि शक्यते। हे कुलेशी कुलस्य कुलं शक्तिरित्याहुः अकुलं शिव उच्यते। अकुलः शिव अकुलं शिव उच्यते। तो हे कुलेशी कुलस्य ईशित्री ईशानी तत्र प्रशांत ऐश्वरपदे यः तव उदयः तं सृष्टिराश्रयति। तत्र या सृष्टिः ततः उदेति तस्याः पंचवाहता अर्थात् पंच प्राणानां पंच प्रवाह रूपात्मिका सृष्टिः ततः प्रशांतिपदात् उद्भवति। विश्वमूर्ति यददृष्टविग्रहं तत्प्रशान्तिपदमैश्वरं वपुः। भगवत्या एकस्तु विश्वमूर्तिः तत्र अदृष्टविग्रहं द्वितीयं परम अर्थात् यद् अदृष्टविग्रहं भवति भगवत्याः परमरूपं विश्वमूर्तिः अपरं रूपम् और तत्प्रशान्तिपदमैश्वरं वपुः। यद् अदृष्टविग्रहम् अपि विश्वमूर्त्याकारेण और अदृष्टविग्रहाकारेण भगवत्या द्वे रूपे यत्र प्रशान्तिपदं प्राप्नुवन्ति तद् भगवत्याः ऐश्वरं वपुः। अत्रैव भगवता भाष्यकारेण उक्तं शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम्। शशिमिहिरवक्षोरुहयुगम् इति विश्वमूर्तिविपेक्षया। अदृष्टविग्रहं तत्र नवात्मान व्यूह नवक रूपेण भगवती यत् परमेश्वरस्य शरीरभूता परमेश्वरः एव स्वयं परायाः रूपेण समरस परानंद परयो परानंद एव परावाक् रूपेण स्वात्मानं विभर्ति। अर्थात् प्रसरोन्मेष दिशायां
और पंचकृत्य संपादनाय पराम्बामाश्रित्य परमेश्वर एव तत्तत् रूपं विभरति और तेनैव स अर्थ स्वयं निर्विशेषस्य निरवयवस्य परमात्मनः परानन्दस्य शरीरित्वमेव नास्ति। परानन्दस्य निरवयवत्वात् करपादादि करणादिरहितत्वात् अन्तःबहिष्करणाद्यतीत अतीतस्य परमेश्वरस्य स्वप्रकाशात्मनः स्वसंविदाकारस्य शरीरं कुतः? तो तत् मन्दमध्यानामनुग्रहाय उत्तमाधिकारिणः तु स्वात्माभेदेन परमेश्वरम् अधिगन्तुं शक्नुवन्ति योगादिभिः और तत्र गुरु अनुग्रहेण शक्तिपादादिभिः छिन्न मलसम्पर्काः ते स्वयं स्वात्माभेदेन अभ्युपगन्तुं शक्नुवन्ति। स्वयं स्वात्मानम् आत्मन्येवात्मानम् अनविश्येत इति उपनिषदः। शान्तोदान्तः उपरतस्तितिक्षुः विद्वान् श्रद्धावित्तो भूत्वा आत्मन्येवात्मानमनुपश्येत। तो तत्सर्वेषां व्यापारः नास्ति। अस्ति वा? कथं शिवमणि त्रिपाठी जी? शान्ता दान्तः उपरतः तितिक्षुः श्रद्धा विद्वान्। तो एवं शांत शमदमादीन संपाद्य और तितिक्षा शमदमादीन संपाद्य और विद्वान वह पोह विचक्षण सन आत्मन्येवात्मानम् अर्थात स्वात्मा भेदेन पश्येत अनुपश्येत तत्सर्वेषां सर्वे एवं उत्तमाधिकारिणः न भवन्ति। मंदमध्याधिकारिणाम् उपकाराय यथा ब्रह्मणः रूपकल्पना उपासकानां कार्यार्थं ब्रह्मणो रूपकल्पना इति ब्रह्मणः रूपकल्पना इति वचनात् ये विश्वमूर्तिः आसाद्यते परानन्देन भगवता स एव परानन्दः विश्वमूर्त्याकारेण पराम्बा इति सबलितः पराम्बा सम्पृक्तः स एव विश्वमूर्त्याकारेण बिभर्ति। ऐश्वरं वपुः तत्र ते य उदयः कुलेशित्वं तत्र ऐश्वर शरीरात् यत् उदयः भवति सृष्टेः सृक्षोन्मेषः तत्र कथं जायते तं सृष्टिराश्रयति पंचवाहता। तो तत्र सर्वादौ सृष्टिक्रमे सर्वं जनयति प्राणः चेतोंशून् पुरुषः पृथक् प्राक् संवित प्राणे परिणता प्रत्यभिज्ञा हृदये अपि सप्तदश सूत्रे प्राक् संवित प्राणे परिणता इति आप्तवचनोद्धार एव। प्राक् संवित प्राणे परिणता यद्यपि मूल सूत्रे नास्ति क्वापि तथापि प्रतिभिज्ञा हृदयस्य कस्मिंश्चित् टीकायां क्षेमेन्द्रस्य टीकायां क्षेमेन्द्रेण मन्ये अन्यत्र स्मात् उदाहृत्य तत्र प्रक्षिप्तम्। त्वत्प्रशान्तिदं त्वत्प्रशान्तो प्रशान्तेराधारभूतं हे कुलेशी मात्रमेयमिति लक्षणं कुलमिति लक्षितस्य कुलस्य ईशः शिवः कुलेशः तस्य पत्नी कुलेशी। वयं तु कुलम अकुलः शिवः और कुलम शक्तिरित्याहुः। तो स्वकुले या कुलं शासते इति शक्तिः स्वयं अकुलः शिवः कुलोत्तीर्णः शिवः भवति। तस्य अत्र कश्चित् हस्तक्षेपः नास्ति। अत्र कुलेशी कुलरूपस्य सामरस्यापन्नस्य ऐश्वरं वपुः तत्र तस् ईशः कुलस्य ईशः शिवः कुलेशः तस्य पत्नी कुलेशी इति अत्र किञ्चित् शैव शैव शैवपक्षः अत्र उपन्यस्तं। वस्तुतस्तु कुलं नाम देवी एव। कुलकुंडलिनी इत्यादि कुलकुंडलिनी कौलमार्गतत्परसेविता इत्यादि सूत्रा इति नाम्नां व्याख्यानावसरे असौ भास्कररायः
अस्य व्याख्याने कुलं नाम देवी एव भवति। कुलेश्वरी तस्य ईश्वरी कुलं तं व्याप्य ये करपादादीनां करपादादीनाम् इत्यादीनां सञ्चालनं यदा जनाः कुर्वन्ति तथैव कुलेशी स्वशरीरभूतस्य कुलस्य नियमनं करोति। अतैव कुलेशी कुलस्य ईशानी शक्तिरूपा। तत्सम्बोधनं हे कुलेशी तव सामरस्यापन्नं यदैश्वर्यं वपुः तव उदयेन सविशेषं विश्वमूर्तिं विश्वात्मकम्। तव उदयेन तत्र उदयेन तव उदयेन वा पाठ तव पाठे पुस्तके किं लिखितं भोविभट्टजी? तत्र ते य उदयः। तत्र ते य उदयः कुलेशितं। तत्र उदयः भवति सामरस्यापन्नम् ऐश्वर्यं वपुः। ततः यत् पुनः ये भवति भूयः स्यात् प्रतिमीलनम्। यस्य शिक्षा भवति पञ्चकृत्यानां सातत्यं भवति। प्रथमे अस्माभिः उच्यते मङ्गलाचरणे ओम नमः शिवाय सततं पञ्चकृत्यविधायिने। पञ्चकृत्यं सततं विदधाति इति सततं पञ्चकृत्यविधायिने पञ्चकृत्यानां सातत्यं भवति। तत्र सातत्ये पुनः सृष्टिः यथा पूर्वमकल् वैदिकेषु अपि सृष्टिः तद्वदेव वर्तते। केवलं मीमांसकानाम् आग्रहः वर्तते न कदाचित् अनीदृशं जगत्। अत्र तु प्रति प्रलयान्ते पुनः सृष्टिर्भवति। पुनः सा च सृष्टिः परमेश्वरेण निधिष्यता सृष्टिः स्थीयते। तस्याः सृष्टिः स्थितिर्भवति। पुनश्च परमेश्वरे प्रविलीयते। पुनश्च तत्र परमेश्वरः स्वात्मानं तिरोदधाति। पुनश्च सा तिरोदधाति। तदनन्तरं भवति सृष्टेः तं सृष्टिं परमेश्वरः सृष्टिं तिरोदधाति। तदनन्तरं परमेश्वरः अनुगृह्णाति। तत्र अनुग्रहकृत्यस्य अक्रमतः अपि सृष्टिसमये सृष्टिश्च अनुग्रहः, स्थितिश्च अनुग्रहः, प्रलयश्च अनुग्रहः। एवं वस्तुतः सा परम अनुग्रहमयी एव। तत्र अन्ये अवशिष्टेषु चतुर्षु कृत्येषु अनुग्रहकृत्यस्यैव प्राधान्यं स्वीक्रियते। महेशुना विना गुप्तः अपि सा सृष्टिः मुख्यतः सा देवी मुख्यतः अनुग्रहमयी एव। अनुग्रहकृत्यस्यैव तावत् प्राधान्यं वर्तते। तत्र आद्ये विग्रहे यस्ते उदयः आद्ये विग्रहे यः तव उदयः अर्थात क्षोणमे स्वातंत्र्य शक्तेः परमेश्वरस्य स्वातंत्र्य शक्तिः इच्छाशक्तिर्वा यदुन्मेषः उदयः पंचवाहत पंचप्राणता रूपा आद्या सृष्टिः स्वनिमित्तत्वेन आश्रयति इति योजना। तो तत्र सर्वादौ पंचप्राणाः भवन्ति। यहापि पंचप्राणाः पुर्यष्टकादि वेदांत प्रक्रियासु पंचप्राणाः मनोबुद्धिः ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि इति आहत्य सर्वादौ पंचप्राणाः तदनन्तरं मनोबुद्धिः इत्यादिषु पंचप्राणानां समावेशः भवति। तत्र उदयेन पंचप्राणरूपतया एव सर्वतः प्राक् संवित् परिणमति इत्यत्र मानं तु प्रतिभिज्ञाहृदये सप्तदशसूत्रे प्राक् संवित् प्राणे परिणता इति आप्तवचनोत्थार एव। तत्र साम्प्रतं यत् पराशक्तिरूपं महाकाळीरूपं तस्य विवर्तभूता विकाराः शिञ्जिकाख्या वर्णमालाः पयोधैर्विकारभूता वीचय इव। अथ साम्प्रतं यत् पराशक्तिरूपं महाकाली स्वरूपं तस्य विवर्तभूता विकारा शिञ्जिकाख्याः पयोधैर्विकारभूता वीचय इव।
तद ताभिश्च वर्णमात्रकाभिः मंत्रमात्रकाभिः अवयवभूतैः आरब्धम अर्थपंचकम पृथिव्यप्तेजो वायु आकाश रूपम सूक्ष्म रूप भूत सूक्ष्म रूपम भूत सूक्ष्मं तन्मात्र विपदेश्यम ततश्च महाभूतोत्पादक क्रमेण विविधानि सूक्ष्मानि स्थूलानि च शरीराणि भौतिकानि अन्यानि कार्याणि चेत् च इति आगमकृतान्तं पुरस्कृत्य महाकालीम् अंबिकां स्तौति या परा स्फुरति शक्तिरंबिके या परा स्फुरदिशक्तिरम्बिके तत्र हि त्वयि पयोधिवीचिवत् तत्र हि त्वयि पयो दिवि जीवत चिञ्जिका अवयवकार्थपञ्चकम् सिंजिका अवयवकार्थपञ्चकम् वर्तते विविधसूक्ष्मविग्रहम् वर्तते विविधसूक्ष्मविग्रहम् तत्र हे अंबिके या पराशक्तिः स्फुरति अर्थ पंच प्राणात्म रूपेण प्राण रूपेण या शक्तिः पराशक्तिः स्फुरति तत्र हि त्वयि पयोधिवीचिवत् त्वयि पयोधिस्थानीयायां त्वयि स्थानीयां त्वयि वीचिवत् शिञ्जिका वयवकार्थपञ्चकं शिञ्जयः फेन् इत्यादि फेन् बुद्बुदादीनि तत्र समुद्रस्य भवति फेन् इति फेनिलः समुद्रस्य बीचयः पयोधिबीचेषु शिञ्जिका अवयवार्थवत् शिञ्जिका अवयवकार्थपञ्चकं वर्तते विविधसूक्ष्मविग्रहम् तत्र शिञ्जिका इति पदेन शिञ्जिका इत्यस्य स्थूलो अर्थः भवति यत्र वीचीनां शिञ्जिका अर्थात ये फेन बुद्बुद इत्यादि रूपेण इत्यादि एव तस्य अर्थः भवति शिञ्जिका इत्यस्य कोशे को अर्थः अन्विष्यताम् शिञ्जिका शिञ्जीव अत्र शिञ्जिका शब्दस्य शिजि अव्यक्ते शब्दे च इति अर्थः कृतम् व्योत्पत्तिको अर्थः अत्र उपन्यस्तं गुरोश्च हलः इति अप्रत्यये तदन्तात् टापि सिंजा शब्दात् स्वार्थे कनि शब्दार्थको निष्पन्नः अत्र समीचीनं सिञ्जीत सिञ्जिनी शब्दः वर्तते सिञ्जिकानि शिञ्जि किं वर्तते सिञ्जीत शिञ्जीत इति किं क्रियापदं वर्तते सिजि भावे कृता भूषणध्वनो अमरः भूषणध्वनौ तो शिञ्जि पयोधिवीचिवत् शिञ्जिका वयव सिञ्जि इति सिञ्जितं क्रियापदपक्षे तु सिञ्जिका ध्वनिर्भवति पयोधिवीचौ च ध्वनिः अपि सम्यक् भवति ध्वनिः कथं रथघोषः समुद्रघोषादिवत् सिञ्जिका अवयवकार्थपञ्चकं सिञ्जी भवति रथघोषः समुद्रघोषः तत्र यद्यपि सिञ्जीघोषे अर्थस्य सम्बन्धाभावात् तत्तु केवलं ध्वनिमात्रं भवति किन्तु या परमेश्वरी अर्थात या पराम्बिका स्थानीयः पयोदधि अर्थात चिदम्बुधिः चिदसागरस्य वीचयः तासां या ध्वनिः शिञ्जितं तत्तु तत्र तु अर्थसंयोगः नूनं स्यात् अर्थराहित्यं तत्र अर्थराहित्यं तत्र न संभवति शिञ्जिका अवयवकार्थपञ्चकं वर्तते विविधसूक्ष्मविग्रहं तत्र अर्थपञ्चकं तत्र पयोधेः तटे समुद्रघोषादिकं यत् भवति तत्र पयोधिवीचि तुल्यं तत्र किं भवति अर्धपञ्चकम्
अर्थपञ्चकम् अर्थपञ्चकं नाम अस्य अर्थपञ्चकम् इति अग्रे श्लोके अग्रिमश्लोकेन अस्य संगतिः भविष्यति। अतः अर्थपञ्चकम् इत्यनेन प्राणा एव पञ्चप्राणा एव स्वीक्रियन्ते। यद्वा पञ्चवाः पञ्चवाः दशस्रोतपञ्चवाः इति आगमानां तत्र प्रामाण्यम् उद्गमः तत् तन्त्रान्तरे तन्त्रसारे लिखितम्। पञ्चवाः आगमानां तत्पुरुषेशान् वामदेव सद्योजात अघोर इति पञ्चमुखीभ्यः पञ्च अवयवानां पञ्च आगमानां पञ्च आम्नायानाम् उत्पत्तिर्भवति। और दश एकादश रुद्रेभ्यः आगमशास्त्रं प्रणीतम्। तो अत्र शिञ्जिका अवयव अर्थपञ्चकम् अत्र एवं रूपकं स्यात् यत् भगवती चिदाम्बा चित्स्वरूपिणी चित्सागरे संवितसमुद्रे समुद्रस्थानीया भगवती तस्य वीचिभिः समुद्रघोषेण पंच शिञ्जिका अवयवक अर्थपञ्चकं तस्य रथघोषे तद् समुद्रघोषे अर्थपञ्चकम् अर्थात् पञ्चाम्नायानाम् उत्पत्तिर्भवति। पंचकं वर्तते विविध सूक्ष्म विग्रहं तत्र सूक्ष्मतीव सूक्ष्म विग्रहं मंत्रात्मकं तत्र पंचाम्नायेषु मंत्राः भवन्ति नानाविधा संख्या मंत्राः। विविध सूक्ष्म विग्रहम् इत्यत्र शिञ्जितं शिञ्जितं भवति क्रियापदं शिञ्जिका अवयवं शिञ्जितस्य शिञ्जिकायाः अवयवं तत्र समुद्रघोषादीनाम् अवयवरूप अर्थभूताः ये पञ्चाम्नायाः सन्ति और पञ्चाम्नायानां तत्र विविध सूक्ष्म एषु एव भगवत्याः नानाविधरूपाणां एषां मन्त्राणां प्रतिपाद्यत्वं भवति इत्यपि अस्य अर्थः सुष्ठुतरः सम्यक् श्लिष्टतरः भवति। शिञ्जिका अवयवकार्थपञ्चकम् इत्यत्र शिञ्जिका वर्णमात्रिका शिञ्जिका अत्र शिञ्जितं शिञ्जिका वर्णमात्रिका अवयवा यस्य इति अर्थपञ्चकम् अन्यपदार्थम् आदाय षष्ट्यर्थे बहुव्रीहि कप् और तदन्तस्य अर्थपञ्चकेन साकं कर्मधारयः। शिञ्जिका अवयवक अर्थपञ्चकम् ये एकम् एव पदं समस्तं पदं वर्तते। षष्ट्यर्थे बहुव्रीहिकं तदन्तस्य अर्थपञ्चकेन साकं कर्मधारयः। विविध सूक्ष्म विग्रहम् इत्यत्र बहुव्रीहि षष्ट्यर्थे बहुव्रीहि और कर्मधारयः तदन्तस्य अर्थपञ्चकेन साकं कर्मधारयः। विविध सूक्ष्म विग्रहम् इत्यत्र विविधा सूक्ष्म विग्रहा यस्मात् इति अर्थपञ्चकम् अन्य पदार्थम् आदाय पञ्चम्यर्थे बहुव्रीहि तत्रैवं सति एषा पदयोजना भवति। शिञ्जिका अवयव अर्थपञ्चकम् इत्यस्य एकस्तु बहुव्रीहि समासः षष्ट्यर्थे अर्थपञ्चकम् अन्य पदार्थम् आदाय षष्ट्यर्थे बहुव्रीहि तत्र कप् प्रत्ययेन बहुव्रीहि समासः भवति। तदनन्तर बहुव्रीहि अन्यपदपदार्थः अन्यपदप्रधानं तदन्तस्य अर्थपञ्चकेन साकं कर्मधारयत् द्वितीयपदप्रधानं। विविध सूक्ष्म विग्रहम् इत्यत्र विविधा सूक्ष्मा विग्रहा यस्माद् इति अर्थपञ्चकम् अन्यपदार्थम् आदाय पञ्चम्यर्थे बहुव्रीहि तत्रैवं सति एषा पदयोजना भवति। हेयम्बिके या पराशक्तिः अपरशक्तेः तद्विकाराणां च भूतभौतिकानाम् उपादानत्वेन सर्वत्र अनुगता स्फुरति तन्त्रपराशक्तिरूपायां त्वयि पयोधौः वीचिवत् विविध सूक्ष्म विग्रहं शिञ्जिका अवयवकार्थपञ्चकं वर्तते हि तत्र हि शब्दः शास्त्रप्रसिद्धिं विद्वदनुभवप्रसिद्धिं च अवद्योतयति इति टीकाकारः। अथ साम्प्रतं परा परापरा अपरा कालकर्षिणी इत्येता भगवतः शक्तयश्चतस्रः प्रधानीभूता ताश्च प्रत्येकं त्रिविधैव वर्तन्ते
सृष्टौ स्थितौ संहारे चेति द्वादश भवन्ति एतासामेव षडद्भिर्वर्णपदमन्त्रकलातत्त्वभुवनात्मकैः जृम्भणं प्रागुक्ताः चतस्र शक्तयोः नित्यत्व विभुत्वाभ्यां देशकाल अपरिच्छेद्यतया अक्रमा अपि षडध्वरूपजृम्भिताः क्रमपदं भवन्ति किञ्चैताः संविदुरूपा शक्तिमतोः अनतिरेकात् इति आगमसिद्धान्तं सूचयन् मातरं स्तौति त्वन्मुखं त्रिपथनेत्रिभात्मकम् मुखम त्रिपथ नेत्रिभात्मकम शक्तिवृन्दमिह तुर्यथागमम् शक्तिवृन्दमिह तुर्यथागमं द्वादशक्रमपदं पदादिभिः द्वादशक्रमपदं पदादिभिः जृम्भितं जगति तच्चतुस्त्रिकैः। जृम्भितं जगति तच्चतुस्त्रिकैः। तो इदानीं कालकर्षिण्या भगवती परा अपरा यत् त्रिशूलं यद् भगवत्याः रूपं भवति त्रिशूलं जानाति त्रिशूलं जी त्रिशूलस्य कण्डकेषु तस्य को अर्थः त्रिशूलस्य कण्डकेषु एकः परा भवति परापरा भवति तृतीयः अपरा भवति तो एवं त्रिशूलं त्रिभिः शूलात्मिका भवति त्रिशूलम् एव भगवत्याः रूपं भवति। ये उत्तराञ्चले उत्तराखण्डे हिमाचले और तत्रापि अन्यत्र काश्मीरेषु अपि त्रिशूलं स्थापितं वर्तते उत्तरकाश्याम् अपि त्रिशूलं वर्तते शक्तिशूलं। तो तस्य त्रिशूलस्य कण्टकेषु परा परापरा अपरा इति त्रयाणां देवीनां तत्र देवीनां तत्र स्थितिर्वर्तते। कालकर्षिणी इत्येता भगवतः शक्तयश्चतस्रः प्रधानीभूता परा परापरा अपरा और तृतीया काल ये स्तंभः भवति कालकर्षिणी तस्योपरि कण्टकत्रयं भवति परा परापरा अपरा। तो एवं तत् शिवस्य शम्भोर्हस्ते यत् त्रिशूलं वर्तते स च शूलं तस्य किं भवति शक्तिरेव। तो तस्य शक्तिभूता कालकर्षिणी परमेश्वरस्य शक्तिभूता कालकर्षिणी शक्ति कालकर्षिणी माता मातुः त्रिशूलाकारतां प्राप्ता तस्याः कण्टकेषु परा परापरा अपरा इति शक्तयः भवन्ति ताश्च प्रत्येकं वर्तन्ते ताभिः एव भगवान् सृष्टिस्थितिलयः ये यत् प्रोक्तं त्रयशूलनिर्मूलनं शूलपाणि तत्तु केवलं शूलपाणिः त्रयशूलनिर्मूलनाय भक्तानाम् अधिदैविक आध्यात्मिक और अधिभौतिक तापानां निराकरणाय मन्ये हे शिव तव हस्ते त्रिशूलं गृहीतं तत् केवलम् उपमा एव तत्र तत् केवलं तत् किं भवति यस्य नाम उत्प्रेक्षा मात्रं वर्तते। आगमिकरहस्ये त्रिशूलं भवति परा परापरा अपरा इति कण्टकयुक्तम् और कालकर्षिणी इति स्तंभयुक्तं त्रिशूलं भगवत्याः शक्तिरूपं तं च शक्तिरूपं भगवान् शिवः स्वहस्ते धारयति और तेनैव शूलेन पंचकृत्यानि और भंग्या एवं आहत्य 12 कृत्यानि संपादयति इति तन्मुखं त्रिपथनेत्रिभामकं शक्तिवृन्दमिह तुर्यथागमम् इति यद् यथागमम् इति पाठभेदः निरस्तं केनचित्। तो अस्य व्याख्यानं श्वः अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभास।